श्रीगुरुभ्यो नमः। भूषणसारः स्फोटनिर्णयः। इदानीं पूर्वतनकक्ष्यायाम् आदेशस्य एव वाचकत्वं स्थानिनः न वाचकत्वम् इति वैयाकरणानां मतं। कुत्र वर्णस्फोटविवरणवेलायाम् अयं विचारः आगतः। वर्णशब्देन प्रत्ययः अथवा प्रकृतिः ग्रहणं। तदानीं तावत् कस्य वाचकत्वम् इति पृष्टे प्रयोगेषु श्रूयमानस्य आदेशस्य एव वाचकत्वम् इति वैयाकरणानां मतं। स्थानिनां वाचकत्वं स्थानिनां स्मरणपूर्वकं स्थानिनां वाचकत्वम् इति नैयायिकाः वदन्ति। तत्र तेषां प्रत्याख्यानाय व्यवस्थितेः व्यवहृतेः तद्धेतुन्यायतस्तथा इति एतत् त्रिदयं गतकक्ष्यायां प्रतिपादितं। किञ्चाख्यातेन शत्राद्यैः लडेव स्मार्यते यदि कथं कर्तुः अवाच्यत्ववाच्यत्वे तद्विभावय इति एतत् पाठनीयं। किञ्च कः विवक्षितः इत्युक्ते किञ्च इत्यारभ्य व्याख्याति। तत्र नैयायिकानां मतम् एवं विद्यते। इदानीं पचति इति एकः प्रयोगः। पचन् पचन्तौ पचन्तः इति पचन् इति एकः प्रयोगः। पचति इति आख्यातान्तं तिङन्तं, पचन् इति तावत् शत्रुप्रत्ययान्तं। प्रक्रियां यदि पश्यामः, पचति इत्यत्रापि पच् लट् इति लट् एव स्थाने, लटः स्थाने तिप् प्रत्ययः भवति। लस्य तिप्तस्जि इति। पचन् इत्यत्र पच् तत्रापि लट् लकारः, लटशत्रशानचो इति सूत्रेण तत्र लकारस्य स्थाने लट् लकारस्य स्थाने शत्रुप्रत्ययः आगच्छति। एवञ्च पचति इति वा भवतु पचन् इति वा भवतु, उभयत्र स्थानी भिद्यते, उभयत्र आदेशः भिद्यते, उभयत्र स्थानी तावत् एकः एव। एवमस्ति स्थितिः। नैयायिकैः किम् उक्तं? तत्र स्थानी एव वाचकः इति तेषां मतं। वैयाकरणानाम् आदेशः वाचकः इति मतम्। अत्र पश्यतु, नैयायिकाः किं वदन्ति? पचति इत्यत्र ति इति प्रत्ययः विद्यते किल, तस्य कृतिः एव अर्थः इति वदन्ति। पचति इत्यत्र तावत् प्रत्ययस्य अर्थः कृतिः, पचत् इति तावत् तत्र प्रत्ययस्य अर्थः कर्ता। एवं तयोः। इदानीम् अयमेव तेषाम् अभिप्रेतः अर्थः। तैः तद्रीत्या शब्दबोधः वर्ण्यते। देवदत्तः पचति इत्यत्र तावत् विक्लित्यनुकूल पाकानुकूलकृत्याश्रयः देवदत्तः इति। पचति इत्यत्र ति इत्यस्य यः ति इति मास्तु, प्रत्ययस्य यः अर्थः कृतिः, तादृशकृतेः प्रथमान्तार्थे अन्वयः। एवञ्च कृत्याश्रयः देवदत्तः इति तेषां बोधः। पचन् इत्यत्र तावत् शत्रुप्रत्ययस्य कः अर्थः? कर्ता अर्थः। पाकानुकूलकृतिमान् देवदत्तः। एवञ्च पाकानुकूलकृतिमान् इति कस्य अर्थः? पचत् इति शत्रुप्रत्ययान्तस्य अर्थः। पाकानुकूलकृतिमदभिन्नः देवदत्तः। पाकानुकूलकृतिमान् यः विद्यते स एव देवदत्तः इत्येवम् अन्वयः। तत्र उभयोः अपि समानविभक्त्यन्तयोः पदयोः पदार्थयोः अभेदान्वयः। यद् तैः उच्यते तत् साधु। इदानीं वैयाकरणः नैयायिकं प्रति पृच्छति, पश्यतु, इदानीं त्वया किम् उक्तं? स्मृतस्य स्थानिनः एव वाचकत्वम् इति उक्तं। तर्हि पचति इति वा भवतु पचत् इति वा भवतु, उभयत्र एकत्र तिङ्प्रत्ययः अन्यत्र शत्रुप्रत्ययः इति यद्यपि आदेशे भेदः अस्ति, परन्तु स्थानिविषये तावत् स्थानी एकः एव। स्मृता लः लकारस्य स्थाने एव, स्मृतात् स्थानिनः एव
बोधः इत्युक्ते उभयत्र स्थाने समानः इति कृत्वा उभयत्र बोधः तावत् समानः एव स्यात्। यदि कृतिः एव उभयत्र स्यात् अथवा कर्ता एव स्यात् तत् कथं तादृशभेदकल्पने तावत् क्लेशः स्यात् तव पक्षे। मम पक्षः वैयाकरणानां कः पक्षः आदेशः एव वाचकः इति पक्षे तावत् अत्र तावत् आख्यातम् आदेशः तत्र तावत् कृत्प्रत्ययः आदेशः इति कृत्वा कृत्प्रत्ययस्य कर्तार्थः इति भेदार्थम् अर्थे तावत् भेदं कल्पयितुं शक्नुमः। अतः अस्माकं पक्षः एव युक्तः इति वदति। अपि च लकारस्यैव वाचकत्वे तव स एव पक्षः। कृत्तिङोः कर्तृभावनावाचकत्वव्यवस्था त्वत्सिद्धान्तसिद्धा। सा व्यवस्था कथं सिद्धा? नैयायिकसिद्धान्तेन सिद्धा विद्यते सा व्यवस्था। व्यवस्थायाः स्वरूपं किम् इत्युक्ते तत्र कृतः कर्तृवाचकत्वं तिङः तावत् भावनावाचकत्वं। कृत्तिङोः कर्तृभावनावाचकत्वव्यवस्था। कृतः कर्तृवाचकत्वमेव तिङः व्यवस्था तावत् न सिद्ध्येत् इत्यत आह किञ्चाख्यात इति तदुक्तम्। आदेशानां वाचकत्वे च तिङ्त्वेन भावनायां शानजादिना कर्तरि शक्तिः इति उपपद्यते विभागः इति भावः। अस्माकं पक्षे तावत् आदेशाः एव वाचकाः इति अङ्गीकारात् तिङ्त्वेन भावनायां शक्तिः विद्यते। आदेशः किं रूपः? तिङ्त्वावच्छिन्नः। एवञ्च तिङ्त्वावच्छिन्नस्य आदेशस्य कुत्र शक्तिः? भावनायां। तत्र तव मते अस्माकं मते न। एवञ्च अस्माभिः अत्र यः सिद्धान्तः अस्मिन् विषये आद्रियते सः सिद्धान्तः त्वत्सिद्धान्तानुगुणः भवितुमर्हति। कुत्र इत्युक्ते एवञ्च आदेशानां वाचकत्वम् उत स्थानिनां वाचकत्वम् इत्यत्र अस्माभिः यन्मतम् अङ्गीक्रियते तत् अन्यत्र तव मतानुकूलं विद्यते। इदानीं शानजादिना कर्तरिशक्तिः इति उपपद्यते विभागः इति भावः। न च शानजादौ कृतिः लकारार्थः आश्रयः शानजर्थः इत्यस्तु कर्तरिकृत् इत्यनुशासनात् इति शङ्क्यम्। स्थान्यर्थेन निराकाङ्क्षतया शानजानो कर्तरि इत्यस्य अनन्तरं सः वदति ननु स्थानिनः एव शक्तिः परन्तु सः स्थानी लकारः विद्यते किल। एकत्र तस्य लकारस्य स्थाने शानजागतः यद्यपि अन्यत्र तावत् तस्य लकारस्य स्थाने तावत् आख्यातम् आगतम्। एवञ्च आख्यातेन यः स्थानीयलकारः स्मर्यते तदानीं तादृश आख्यातस्मृतः सन् स्थानीयलकारः भावनां प्रतिपादयति। कर्तृप्रत्ययेन स्थितः सन् स्मृतः सन् सः एवं कल्पयितुं शक्नुमः इति नैयायिकः वदति। यदि एवं नैयायिकः वदति अथवा यदि नैयायिकः एवं शङ्कते तर्हि सा शङ्का विफला। किं कारणम् इत्युक्ते पश्यतु स्मृतात् यदि कश्चन स्मर्यते तेन कश्चन बोधः भवति किल। बोधे जाते पुनः आकाङ्क्षा नैव उदेति किल। इत्युक्ते इदानीं स्मरणपर्यन्तमेव सः अपेक्षते। कः अपेक्षते? आदेशः अपेक्षते। स्मृते सति स्मृतात् तस्मात् यदि बोधः भवति बोधे जाते सः शब्दः तावत् निराकाङ्क्षः भवति। एवञ्च आकाङ्क्षा शान्ता। कः अर्थाकाङ्क्षा किल। अर्थाकाङ्क्षा तावत् शान्ता। यः शब्दः स्मृतः तेन स्मृतात् शब्दात् अर्थबोधो जातः इति कृत्वा पुनः तावत् केन सः स्मृतः? शानजा स्मृतः वा? तर्हि एवं इत्येवम् आकाङ्क्षा एव नोदीयात्। अतः एवं कथनं तावत् उचितं नास्ति इति वैयाकरणः वदति। शानजादौ कृतिः लकारार्थः। मया एव किम् उक्तं?
शानजादिना स्मृतः इति मया पाठनसमये उक्तं, ग्रन्थे तथा नास्ति। शानजादौ लकारार्थः कृतिः इत्युक्ते यदा कृत् प्रत्ययाः प्रयुज्यन्ते तदानीं लकारस्य कृतिः अर्थः। शानजादौ इत्युक्ते कृत् प्रत्ययाः। आश्रयः शानजर्थः इत्यस्तु। किम्? तदेव तदानीं पश्यतु। एवं किञ्चित् कश्चन भेदः पश्यतु। यत्र शानच् प्रत्ययः विद्यते, शानच् प्रत्ययः मया अस्माकं पाठनसमये अस्माभिः शत्रुप्रत्ययः उक्तः, पचत् इत्यत्र शत्रुप्रत्ययस्य कः अर्थः इत्युक्ते कर्ता अर्थः। तेन स्मृतस्य लकारस्य तावत् कृतिः अर्थः। एवञ्च कृत्याश्रयः कर्ता तिष्ठति इत्येवम् उभयोः अन्वयः भवतु। कस्य स्मृतस्य स्थानिनः यः अर्थः, स्मारकस्य आदेशस्य यः अर्थः, एवं रीत्या उभयोः अन्वयः भवतु। शानजादौ लकारार्थः कृतिः, शानजर्थः आश्रयः। अवगतं वा इत्यस्तु। किमर्थम् एवम् अङ्गीकर्तव्यम् इत्युक्ते व्याकरणसूत्रमेव प्रमाणं। व्याकरणसूत्रमेव कर्तरि कृत् इति वदति। यत् व्याकरणसूत्रं लकारं किञ्चित् कल्पयति, यत् व्याकरणसूत्रं लकारस्य स्थाने कृत्प्रत्ययः अयमयं कृत्प्रत्ययः प्रवर्तते इति यत् व्याकरणसूत्रं वदति, तदेव व्याकरणं कर्तरि कृत् इत्यपि वदति। एवञ्च कृत्प्रत्ययस्य कर्ता एव अर्थः इति तदेव वदति। एवञ्च तदपि अनुशासनं सार्थकं कर्तव्यं मया। अतः अहं किं वदामि, नैयायिकाः स्थानिनः यः अर्थः सः अर्थः अस्ति। स्थानिनः कः अर्थः? कृतिः अर्थः। सः कृतिः इत्येव किल उक्तम्। उपरि कथनवेलायां भावना इति उच्यते, अत्र तावत् कृतिः इति उच्यते। एवञ्च अवगतं वा? एवञ्च मीमांसकानां मते एव इत्यनेन प्रकृते एव पश्यतु, उपरि पङ्क्ते कर्तृभावनावाचकत्वम् इति प्रयुज्यते, अत्र तावत् कृतिः लकारार्थः। एवञ्च लकारस्य कृतिः अर्थः अस्तु, शानच् प्रत्ययस्य अथवा शत्रुप्रत्ययस्य वा अर्थः आश्रयः अस्ति। आश्रयः नाम कः? कर्ता एव। किमर्थं तद् वक्तव्यं? कर्तरिकृति इति तव पाणिनिना एव उक्तम्। स एव पाणिनिः लः कर्मणि इत्यपि उक्तवान् किल। तर्हि तत्र तावत् अस्माभिः कर्मणि इत्यस्य कर्मत्वम् इति अर्थः वर्ण्यते। पश्यतु, कर्तरिकृत् इति सूत्रे कर्तृशब्दस्य कर्तार्थः। कर्तरिकृत् इति सूत्रात् कर्तरि इति पदं तदनन्तरसूत्रे अनुवर्तते किल, तत्र तस्य अर्थः कर्तृत्वम् इति। अवगतं वा? एकमेव पदं कर्तरिकृत् इति सूत्रे तदेव कर्तरि इति पदं विद्यते, तदेव कर्तरि इति पदं लः कर्मणि च इति सूत्रे अनुवर्तते। कर्तरिकृत् इत्यत्र कर्तरि इत्यस्य कर्ता इत्येव अर्थः। अनुवृत्त्यनन्तरं लः कर्मणि इति सूत्रे तस्य तावत् कर्तृत्वे इत्यर्थः। कर्तृत्वं नाम किं? कृतिः। कर्तृत्वं कृतिः। परन्तु अत्रैव लः कर्मणि कर्मत्वम् अर्थः। कर्मत्वम् इष्टं नाम धर्मपरतया तेषाम् अर्थः भवति इति पाणिनेः अभिमतं स्यात्। तर्हि लः कर्मत्वे तत्र लोके प्रयोगे बहवः शब्दाः तावत् किं जातिपरतया अपि प्रयुज्यन्ते। न ब्राह्मणं हन्याति इति ब्राह्मणशब्दः एव प्रयुज्यते, तद्वदेव किल अत्र। एवञ्च सर्वत्र प्रातिपदिकस्य व्यक्तौ शक्तिः जातौ शक्तिः इति पक्षद्वयं विद्यते। कुत्रचित् तदेव प्रातिपदिकं व्यक्तिपरतया प्रयुज्यते, कुत्रचित् तदेव प्रातिपदिकं जातिपरतया प्रयुज्यते। ब्राह्मणं मन्यते इतिवत् तत्र शब्दः तावत् प्रातिपदिकं प्रयुज्यते, स च प्रातिपदिकः धर्मपरतया प्रयुज्यते इति ते वदन्ति। इति कर्मत्वपरतया प्रयुज्यते। किं नाम कर्मत्वम् इत्युक्ते लकारस्य कृतिरेव अर्थः उभयत्रापि। नाम आदेशः
किं शत्रुवा भवतु शानत्वा भवतु नाम आख्यातं वा भवतु लकारस्य कृतिरेव अर्थः आश्रयत्वेन कर्तृत्वं बोधयितुं शक्यते इति कारणात् तत्र क्लेशः न भवति यद्यपि उभयत्र लकारः एव श्रूयते तथापि इति कैः उच्यते नैयायिकैः उच्यते तान् प्रति तावत् तान् प्रत्याख्याति शानजादौ कृतिः लकारार्थः आश्रयः शानजर्थः इत्यस्तु कर्तरिकृति इति अनुशासनात् इति नैयायिकः वदति न च शङ्क्यं तथा शङ्का तव न स्यात् किं स्थान्यर्थेन निराकाङ्क्षतया स्मृतः स्थानि स्मृतात् स्थानिनः अर्थबोधः जायते यदि अर्थबोधः जातः तर्हि अर्थाकाङ्क्षा न भवति यदि अर्थाकाङ्क्षा न भवति तर्हि शानच् प्रत्ययस्य आश्रयः अर्थः इति कथने को वा लाभः अवगतं वा मम तावत् प्रत्ययः प्रयुक्तः तेन अर्थाकाङ्क्षा पूर्णा तदेव अस्य किं वाक्यस्य अर्थः स्थान्यर्थेन स्थानीकः उभयत्र लकारः एवञ्च उभयत्र लकारेण कश्चन अर्थः प्रतिपाद्यते किमर्थं सः अर्थः सः शब्दः स्मर्यते तद्वदतु अर्थबोधनाय एव किल एवञ्च सः स्मृतः तव पक्षे स्मृतः सः स्मृतात् अर्थबोधः जातः तर्हि अर्थविषये आकाङ्क्षा न भवति किम् अर्थान्तराकाङ्क्षा इत्युक्ते तत् उत्थापकं किञ्चित् स्यात् तदेव कृतिः इत्युक्ते कृतिः कर्तारं विना न तिष्ठति लकारस्य स्मरणं भवति आख्यातश्रवणानन्तरं लकारः स्मर्यते लकारस्य कृतौ शक्तिः वर्तते कृतिः इत्युक्ते साकाङ्क्षपदार्थः कर्तारं विना न तिष्ठति इति कारणात् कर्तृकाङ्क्षा भवति तेन एवं बोधयितुं शक्यते तदर्थं तावत् अन्यः शब्दः अस्तु कः इदानीं तावत् पचन् इति वदामः पचन् इत्युक्ते तव पक्षे इत्युक्ते वैयाकरणः वदति नैयायिकं प्रति तव पक्षे पचन् इत्यस्यापि पाकानुकूलकृतिः इत्येव अर्थः स्यात् कृतिः इति एवञ्च शत्रुप्रत्ययात् लट्लकारः स्मृतः स्मृतात् कृतिः इति अर्थज्ञानं जातम् एवञ्च आकाङ्क्षा पूर्णा पुनः शत्रुप्रत्ययस्य कर्ता इति अर्थस्य प्रकृते अपेक्षा नास्ति किं कारणम् इत्युक्ते त्वया किम् उच्यते कृतिः इति अर्थः जातः कृत्याश्रयः कः इति आकाङ्क्षा भवितुम् अर्हति किल किमर्थं न भवितुम् अर्हति इति त्वया उच्यते इत्युक्ते सत्यं तादृश आकाङ्क्षात् इदानीं यः शब्दः प्रयुक्तः प्रयुक्तात् शब्दात् यदि कश्चन अर्थबोधः केनापि प्रकारेण जातः तदानीम् आकाङ्क्षा शान्ता एव तदनन्तरम् आकाङ्क्षा नोदियात् इति न मया उच्यते उदेतु नाम तस्य पूरकः शब्दः आकाङ्क्षापूरकः शब्दः अन्यः कश्चन भवतु नाम इदानीं पश्यतु इदानीं तावत् पचन् इति प्रयुक्तं किल पचन् इति अस्मात् शब्दात् कश्चन अर्थबोधः स्यात् सः अर्थबोधः तव जातः वा आं जातः कथं वदतु पच् इत्यस्मात् तत्र किं पाकः किं विक्लितिः तेषां पक्षे विक्लितिः इदानीं कः शत्रुप्रत्ययस्य स्वतः अर्थबोधकत्वं नास्ति तु त्वया एव उक्तं त्वया आदेशस्य तावत् वाचकत्वं नास्ति इति त्वया एव अङ्गीकृतं मम तावत् कोऽपि अहं कीदृशजिज्ञासया अस्मि इत्युक्ते कोऽपि अर्थबोधः मम स्यात् इति त्वया किमुक्तं तदर्थम् अयम् इत्युक्ते श्रुतः यः आदेशः शत्रुप्रत्ययः सः किं कुर्यात् इति पृष्टे लकारं स्मारयेत् लकारः स्मारितः स्मृतात् लकारात् किं जातम् अर्थबोधः जातः तर्हि पुनः अहमपि आगच्छामि इत्युक्ते मम अवगतं वा प्रयुक्तः कः शब्दः प्रयुक्तः पचति इति तस्मात् बोधः जातः एवञ्च तव कार्यं समाप्तम् इतः परं मम जीवने आकाङ्क्षा एव नोदियादिति नाहं वदामि उदेतु नाम तस्य पूरकः अन्यः कश्चन भवतु आदेशत्वेन यः अस्ति तस्य पूरकत्वं नास्ति किमर्थं न प्रयुक्तेन अनेन शब्देन कश्चन अर्थबोधः जातः इति कृत्वा निराकाङ्क्षा मम आकाङ्क्षा शान्ता सर्वस्यापि श्रुतात् शब्दात्
कश्चन अर्थबोधः जायेत। यदि अर्थः बुद्धः तर्हि आकाङ्क्षा शान्ता। परन्तु तस्मात् अर्थात् यः बोधः, तस्मात् शब्दात् यः बोधः जातः, तस्मिन् बोधे यः विषयीभूतः अर्थः, सः अर्थः कदापि अर्थान्तरं न उत्थापयेतिति न, अर्थान्तराकाङ्क्षा नोत्थापयेतिति न. அவ புறந்த நிராகாங்ஷ சப்தத்துக்கு இது அர்த்தம். உன் வேலை முடிஞ்சிருத்துன்னு அர்த்தம், அவ்வளோதான். आदेशानां स्थानि स्मारकत्वमेव अस्ति, स्थानिनः यः अर्थः तस्य आश्रयः अनेनैव आदेशेन बोद्धव्यः इति न वक्तुं शक्यते. आदेशानां स्थानि स्मारकत्वमेव. இல்லை அது நீ சொல்லணும்டா. ஏன்னா पश्यतु, भिन्नभिन्न आदेशाः श्रूयन्ते अस्माभिः. भिन्नभिन्न आदेशैः भिन्नभिन्नस्थानिनः स्मारयितव्याः. अतः केवलम् आदेशत्वं पर्याप्तम् इति न, आदेशविशेषत्वं तत्र अपेक्षते. यदि तिङ् आदेशे यदि तिङ्त्वं विद्यते तर्हि तिङ्त्वावच्छिन्नः आदेशः लकार लत्वावच्छिन्नं स्थानिनम् एव स्मारयेत्, न तु सुप्त्वावच्छिन्नं स्थानिनं न स्मारयेत्. एवञ्च आदेशविशेषस्य अपेक्षा विद्यते एव. मम तावत् एकः अर्थः स्मारितः किल, तर्हि अस्य शब्दस्य कार्यं समाप्तम् इत्येवं रूपेण आकाङ्क्षा शान्ता भवति. புரியுதா? அதை தான் நான் சொல்ல வந்தேன். எவஞ்ச நீ புரிஞ்சுதா வித்தியாசம்? எவஞ்ச நிராகாங்ஷதையா ஷானஜாதௌ கர்த்தரி இத்தியஸ்ய அப்ரவృత్తேஹே அவகதம் வா அன்யதா கஞாதாவபி பிரவர்த்தேத यदि एवं त्वया न शानचित्यत्र तावत् मया कर्तृरूपः अर्थः अपि स्मार्यते इति न प्रतिपाद्यते. तत्रापि किं वक्तव्यं त्वया? शानच् प्रत्ययः, शानच् शतृ इति एते प्रत्ययाः साक्षात् स्वार्थं प्रतिपादयन्ति. किञ्च शानजादयः लट् प्रत्ययं स्मारयित्वा तद्वारा कृतिरूपम् अर्थं बोधयन्ति इत्यपि वक्तव्यं. परन्तु एतत् तुल्यजातीयाः ये घञादयः प्रत्ययाः सन्ति ते तावत् अर्थं न बोधयन्ति इति त्वया वैषम्यं त्वया कल्पनीयं. वस्तुतः घञ्यपि आदेशः, शत्रुप्रत्ययः अपि आदेशः. कः भेदः? घञ् प्रत्ययः धातोः परत्र साक्षात् जातः, शत्रुप्रत्ययः तावत् धातोः परत्र लकारः लट्लकारः आगतः, तस्य स्थाने आदेशत्वेन आगतः. साक्षात् प्रत्ययः अयम् एवमेव किल, साक्षादयं प्रत्ययः विद्यते. श्रूयमाणः, श्रूयमाणत्वम् उभयत्र आदेशत्वम् इति शब्दः मास्तु, श्रूयमाणत्वम् उभयत्र विद्यते. यद्यपि श्रूयमाणत्वम् उभयत्र विद्यते तथापि एकस्य एव इत्युक्ते अनयोः एव स्वार्थबोधकत्वम् अपि विद्यते, स्वस्थान्यर्थस्मारकत्वम् अपि विद्यते इति एतदुभयम् अङ्गीकर्तव्यं. घञ् प्रत्ययस्य नास्ति. एवमेव कुत्र विसर्गविषये अपि त्वया विसर्गविषये चिन्तयामः. गण्यादिषु इति उक्तं किल, विसर्गविषये साधु भवति इति अहं चिन्तयामि. रामः विसर्गः श्रूयते, श्रूयमानः विसर्गः आदेशः, अतः तस्य बोधकत्वं नास्ति. सः किं कुर्यात् इत्युक्ते तत्र सुप्रत्ययं स्मारयित्वा तद्वारा कर्तृरूपम् अथवा प्रातिपदिकार्थरूपम् अर्थं बोधयेत्. भवतु तव कः अर्थः? अहं तावत् अर्थं न बोधयामि. तर्हि त्वया अयमपि आदेशः अस्यापि स्थाने विद्यते विसर्गस्य. शत्रुप्रत्ययः पचन् इत्यत्र अत् इति विद्यते, सोऽपि आदेशः तस्यापि स्थाने विद्यते. कश्चन बोधयेत् कश्चन न बोधयेत् इति तत्रापि वैषम्यं स्यात्. किञ्च निराकाङ्क्षः इति मया तावत् उच्यते. अवगतम्? अन्यथा घञ्यादावपि प्रवर्तेत. देवदत्तः पचमानः इत्यादि सामानाधिकरण्यानुरोधात् शानतः कर्तावाच्यः स्यात् इत्याशङ्क्य आह. तरबाद्यन्ततिङ्ष्वस्ति नामता कृत्स्विवस्फुटा नामार्थयोरभेदोऽपि तस्मात् तुल्योऽवधार्यताम्. अनन्तरं वदति ननु भेदः विद्यते.
तत्र किं देवदत्तः पचति इत्यस्य देवदत्तः पचन् देवदत्तः पचमानः इत्यस्य च भेदः विद्यते। अतः कुत्रचित् सर्वत्र उत्सर्गः एव इति न, बहुत्र अपवादाः सन्ति। तद्वत् तत्तत् भेदम् आश्रित्य अपवादः अस्माभिः स्वीकर्तव्यः। तद्वत् देवदत्तः पचति इत्यत्र अन्यथा विद्यते, पचमानः देवदत्त इत्यत्र तावत् अन्यथा विद्यते। कथम् इत्युक्ते पचमानः देवदत्त इत्यत्र उभयोः प्रथमान्तत्वं विद्यते। अतः समानविभक्त्यन्तत्वात् उभयोः समानादि तत्र सामानाधिकरण्यं विद्यते, अभेदान्वयः विद्यते, अभेदान्वयः वक्तव्यः। देवदत्तः पचति इत्यत्र तावत् समानविभक्त्यन्तत्वं नास्ति, अतः अभेदान्वयस्य आवश्यकता नास्ति। एवञ्च यद्यपि उभयत्र पचति इत्यत्र ति इत्यस्यापि प्रत्ययत्वम् आदेशत्वं, पचन् इत्यत्र शतप्रत्ययस्यापि प्रत्ययत्वम् आदेशत्वं विद्यते, उभयत्र एकः एव लकारः विद्यते स्थानित्वेन, तथापि उभयत्र समानाकारतया एव अर्थबोधकत्वम् आदेशेषु अथवा स्थानेषु स्यात् इति न। उभयत्र भेदः अवश्यं स्यात्। तत्र पचमानः देवदत्तः इत्यादि प्रयोगानुरोधेन, कीदृशप्रयोगः इत्युक्ते समानविभक्त्यन्तत्वेन प्रयोगः, तदनुरोधेन तत्र किम् अन्यथा अर्थवर्णनं कर्तव्यमेव। देवदत्तः पचमानः इत्यादि सामानाधिकरण्यप्रयोगः दृश्यते। सामानाधिकरण्य अनुरोधात् तदनुरोधेन शानचः कर्ता वाच्यः स्यात्। शानच् प्रत्ययस्य त्वया तव आक्षेपः कः? पचमानः इत्यत्रापि यदि स्थानीय अर्थः त्वद्रीत्या नैयायिकरीत्या सर्वत्र यदि स्थानिनः एव अर्थः त्वद्रीत्या नैयायिकरीत्या, तत्र पचमानः इत्यत्रापि स्थानिनः एव अर्थः भवतु। स्थानिनः अर्थः इत्युक्ते पचमानः इत्यत्र कृतिः एव अर्थः स्यात् इति पृष्टे लोकव्यवहारः अपि अस्माभिः अवलोकनीयः। लोकव्यवहारे पचमानः देवदत्तः इत्युक्ते एव शानच् प्रत्ययस्य कर्तृरूपे अर्थे स्वीकृते एव तत्र पाकानुकूलकृत्याश्रयः इति पचमानः इत्यस्य अर्थः, देवदत्तः इत्यस्य यः अर्थः, उभयोः अभेदान्वयः। कथं? तत्र पाकानुकूलकृतिमदभिन्नः देवदत्तः। एवञ्च तादृशसामानाधिकरण्यरूपः यः अर्थः अनुभवे विद्यते तद उपपादनाय शानच् प्रत्ययस्य कर्तृरूपः अर्थः स्वीकर्तव्यः एव। यद्यपि पूर्वत्र त्वया बहवः किम् आक्षेपाः कृताः, तथापि तान् आक्षेपान् निराकृत्य एवम् अस्माभिः अङ्गीकर्तव्यम्। देवदत्तः पचमानः इत्यादि सामानाधिकरण्यानुरोधात् इत्युक्ते सामानाधिकरण्यं लोकसिद्धं। शास्त्रकाराः किं कुर्युः? सिद्धं किञ्चित्, शास्त्रसिद्धम् अथवा लोकसिद्धं किञ्चित् आदाय एव विचारान् कुर्युः। शानचः कर्ता वाच्यः स्यात् इति आशंका विद्यते। तादृश आशंकां निराकर्तुमाह इत्याशंक्य आह, आशंकां निराकर्तुमाह। तरबाद्यन्ततिङ्ष्वस्ति नामता कृत्स्वपि स्फुटा नामार्थयोरभेदोऽपि तस्मात् तुल्योऽवधार्यताम्। तदनन्तरं वदति किमर्थं तत्र अनन्तरं पश्यामः वा। श्रीगुरुभ्यो नमः।